एतां रामबलोपेतां रक्ष्याम्यसि कृति पठेत् सा चिरायु सुखी पुत्री विजयी विनयी भवेत्। व्योमाचारिणश्चद्मचारिणः नादृष्टमपि रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो नालिप्यते पापैर्भुक्तिमुक्तिं च विन्दति। जगज्जैकैकमन्त्रेण रामनामाभिरक्षितम् यः कण्ठे धारयेतस्य करस्था सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् आदिष्टवान् यथा शाम्यमामरः तथा लिखितवान् प्राता प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रीलोकान् रामं श्रीमन्सनप्रभुः। तरुणो रूपसम्पन्नो महाबलो पुण्डरीकविशालाक्षो चिरकृष्णाजिनम्भरो